श्रीलक्ष्मीहृदयस्तोत्रम् श्रीमहालक्ष्म्यै नमः अस्य श्रीमहालक्ष्मीहृदयस्तोत्रमहामन्त्रस्य भार्गवर्षिः अनुष्टुपादीनि नानाछन्दांसि आद्यादिश्रीमहालक्ष्मीर्देवता श्रीम् बीजम् ह्रीं शक्तिः ऐम् कीलकम् श्रीमहालक्ष्मीप्रसादसिद्ध्यर्थे जपे विनियोगः अथ ध्यानम् हस्तत्वयेन कमले धारयन्तीं स्वलीलया हारनूपुरसंयुक्तां लक्ष्मीं देवीं विचिन्तये पीतवस्त्रां सुवर्णाङ्गीं पद्महस्तद्वयान्वितां लक्ष्मीं ध्यात्वेति मन्त्रेण स भवेत् पृथिवी पतिः मातुलिङ्गम् गदाङ्खेटम् पानपात्रञ्च बिभ्रती नागं लिङ्गं च योनिं च बिभ्रतीं चैव मूर्धनि वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बूनदाभां कनकवसनां सर्वभूषोज्ज्वलाङ्गी बीजापूरं कनककलशं हेमपद्मं दधानाम् आद्यां शक्तिं सकलजननीं विष्णुवामाङ्कसंस्था श्रीमत्सौभाग्यजननीं स्तौमिलक्ष्मीं सनातनीं सर्वकामफलावाप्ति साधनैकसुखावहा स्मरामि नित्यं देवेशि त्वया प्रेरितमानसः त्वदाज्ञां शिरसा धृत्वा भजामि परमेश्वरी समस्तसम्पत्सुखदां महाश्रियं समस्तसौभाग्यकरीं महाश्रियं समस्तकल्याणकरीं महाश्रियं भजाम्यहं ज्ञानकरीं महाश्रियम् विज्ञानसम्पत्सुखदां सनातनीं विचित्र वाग्भूतिकरीं मनोहराम् अनन्तसम्मोदसुखप्रदायिनीं नमाम्यहं भूतिकरीं हरिप्रिया समस्तभूतान्तरसंस्थिता त्वम् समस्त भोक्तीश्वरि विश्वरूपे तन्नास्ति यत्त्वद्व्यतिरिक्तवस्तु त्वत्पादपद्मं प्रणमाम्यहं श्रीः दारिद्र्यदुःखौ घतमोपहन्त्री त्वत्पादपद्मम् मयि सन्निधत्स्व दीनार्तिविच्छेदनहेतुभूतैः कृपाकटाक्षैरभिषिञ्च मां श्रीः अम्ब प्रसीदकरुणा सुधयार्द्रदृष्ट्या माम् त्वत्कृपाद्रविणगेहमिमं कुरुष्व आलोकय प्रणत हृद्गतशोकहन्त्री त्वत्पादपद्मयुगलम् प्रणमाम्यहं श्रीः शान्त्यै नमोऽस्तु शरणागतरक्षणाय कान्त्यै नमोऽस्तु कमनीयगुणाश्रयायै क्षान्त्यै नमोऽस्तु दुरितक्षयकारणाय दात्र्यै नमोऽस्तु धनधान्यसमृद्धिदायै शक्त्यै नमोऽस्तु शशिशेखरसंस्तुतायै रत्यै नमोऽस्तु रजनीकरसोदरायै भक्त्यै नमोऽस्तु भवसागरतारकायै मत्यै नमोऽस्तु मधुसूदनवल्लभायै लक्ष्म्यै नमोऽस्तु शुभलक्षणलक्षितायै सिद्ध्यै नमोऽस्तु शिवसिद्धसुपूजितायै धृत्यै नमोऽस्त्वमितदुर्गतिभञ्जनायै गत्यै नमोऽस्तु वरसद्गतिदायिकायै देव्यै नमोऽस्तु दिविदेवगणार्चितायै भूत्यै नमोऽस्तु भुवनार्तिविनाशनायै धात्र्यै नमोऽस्तु धरणीधरवल्लभायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै सुतीव्रदारिद्र्यविदुःखहन्त्र्यै नमोऽस्तु ते सर्वभयापहन्त्र्यै श्रीविष्णुवक्षस्थलसंस्थितायै नमो नमः विभूतिदायै जयतु जयतु लक्ष्मीर्लक्षणालङ्कृताङ्गी जयतु जयतु पद्मा पद्मसद्माभिवन्द्या जयतु जयतु विद्या विष्णुवामाङ्कसंस्था जयतु जयतु सम्यक् सर्वसम्पत्करी श्रीः जयतु जयतु देवी देवसङ्घाभिपूज्या जयतु जयतु भद्रा भार्गवी भाग्यरूपा जयतु जयतु नित्या ज्ञानवेद्या जयतु जयतु सत्या सर्वभूतान्तरस्था जयतु जयतु रम्या रत्नगर्भान्तरस्था जयतु जयतु शुद्धा शुद्धजाम्बूनदाभा जयतु जयतु कान्ता कान्तिमद्भासिताङ्गी जयतु जयतु शान्ता शीघ्रमागच्छ सौम्ये यस्याः कलायाः कमलोद्भवाद्या रुद्राश्च शक्रप्रमुखाश्च देवाः जीवन्ति सर्वेऽपि सशक्तयस्ते प्रभुत्वमाप्ताः परमायुषस्ते खनितिले विधिर्मलिपिं विसृज्यान्तरम् त्वया विलिखितव्यमेतदिति तत्फलप्राप्तये प्राप्तये तदन्तरफले कमलवासिनी श्रीरिमां। समर्पय समुद्रिकाम् सकलभाग्यसंसूचिका कलयाते यथा देवि जीवन्ति सचराचराः तथा सम्पत्करे लक्ष्मि सर्वदा सम्प्रसीदमे यथा विष्णुर्ध्रुवे नित्यं स्वकलां संन्यवेशयत् तथैव स्वकलां लक्ष्मि मयि सम्यक् समर्पय